पूर्वजास्ते महाराज धर्मज्ञा सत्पथे स्थिताः पाण्डवाः कौरवाश्चैव लोभेन निधनं गताः यत्र भीष्मश्च द्रोणश्च कृपकर्णश्च बाह्लिकः भीमसेनो धर्मपुत्र तथैवार्जुनकेशवौ तथापि युद्धमत्युग्रं कृतं तैश्च परस्परं कुटुम्बकदनं भूरि कृतं लोभातुरैरिह हतो द्रोणो हतो भीष्मस्तथैव पाण्डवात्मजाः भ्रातरपितरपुत्राः सर्वे वै निहतारणे तस्माल्लोभाभिभूतस्तु किं न कुर्यान्नरः किल हैहयैर्निर्हताः सर्वे मृगवपापबुद्धिभिः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां षष्ठस्कन्धे हैहयैर्धनाहरणेन सह भृगूणां वधवर्णनं नाम षोडशोऽध्यायः अथ सप्तदशोऽध्यायः जनमे जय उवाच कथं ताश्च स्त्रियः सर्वा भृगूणां दुःखसागरात् मुक्ता वंशःपुनस्तेषां ब्राह्मणानां स्थिरोऽभवत् हैहयै किं कृतं कार्यं हत्वा तान् ब्राह्मणानपि क्षत्रियैर्लोभसंयुक्तैः पापाचारैर्वधस्व तत् न तृप्तिरस्ति मे ब्रह्मन् पिबतस्ते कृतामृतं पावनं सुखदं नृणां परलोके फलप्रदम् व्यास उवाच शृणु राजन् प्रवक्ष्यामि कथां पापप्रणाशिनीं यथा स्त्रियस्तुता मुक्ता दुःखात् तस्माद्दुरत्ययात् भृगुपत्न्यो यदा राजन् हिमवन्तं गिरिं गताः भयत्रस्त विभग्नाशा हैहयै पीडिता भृशं गौरीं तत्र तु संस्थाप्य मृण्मयीं सरितस्तटे उपोषणपराश्चक्रुर्निश्चयं मरणं प्रति स्वप्ने गत्वा तदा देवी प्राहता प्रमदोत्तमाः युष्मासु मध्ये कस्याश्चेत् भविता चोरुजपुमान् मदंशक्तिसम्भिन्नः स वक्कार्यं विधास्यति इत्यादिश्य पराम्बासा पश्चादन्तर्हिता भवत् जागृतास्तु ततः सर्वा मुदमापूर्वराङ्गणाः काचित्तासां भयोद्विग्ना कामिनी चतुराभृशं दधारचोरुणैकेन गर्भं सा कुलवृद्धये पलायनपरादृष्टा क्षत्रिये ब्राह्मणी यदा विह्वला तेजसा युक्ता तदा ते दुद्रुवुर्भृशं गृह्यतां भद्यतां नारी सगर्भा याति सत्वरा एते ब्रुवन्तसंप्राप्ताः कामिनीं खड्गपाणयः
सा भयार्ता तु तान् दृष्ट्वा रुरोध समुपागतान् गर्भस्य रक्षणार्थं गर्भस्य रक्षणार्थं सा चक्रोशातिभयातुरा रुदतीं मातरं श्रुत्वा दीनां प्राणविवर्जितां निराधारां क्रन्दमानां क्षत्रियैर्भृशतापितां गृहीतामिव सिंहेन सगर्भां हरिणीं यथा साश्रुनेत्रां वेपमानां संक्रोध्य बालकस्तदा भित्वोरुं निर्जगामाशु गर्भसूर्य इवापरः मुष्णं दृष्टे क्षत्रियाणां तेजसा बालकः शुभः दर्शनाद् बालकस्याशु सर्वे जाता विलोचनाः बभ्रमुर्गेर्दुर्गेषु जन्मान्धा इव क्षत्रियाः चिन्तितं मनसा सर्वैः किमेतदिति साम्प्रतं सर्वे चक्षुर्विहीना यज्ञाता स्म बालदर्शनात् ब्राह्मण्यास्तु प्रभावोऽयं सतीव्रतबलं महत् क्षणाद्वामोघसङ्कल्पाः किं करिष्यन्ति दुःखिताः इति सञ्चिन्त्य मनसा नेत्रहीना निराश्रयाः ब्राह्मणीं शरणं जग्मुर्हैहयागतचेतसः प्रणेमुस्तां भयत्रस्तां कृताञ्जलिपुटाश्च ते ऊचुश्चैनां भयोद्विग्नां दृष्ट्यर्थं क्षत्रियर्षभाः प्रसीद सुभगे मातः सेवकास्ते वयं किल कृतापराधारम्भोरु क्षत्रियपापबुद्धयः दर्शनात्तव तन्वङ्गे जाता सर्वे विलोचनाः मुखं तेनैव पश्यामो जन्मान्धा इव भामिनि अद्भुतं ते तपोवीर्यं किं कुर्मः पापकारिणः।